दोन दोन आता जणांपर्यंत अशा श्री ओम श्री गणेशाय नमः। अस्य श्रीराम रक्षा स्तोत्र मंत्रस्य उदकौशिक ऋषिः श्री सीतारामचन्द्रो देवता अनुष्टुप चन्द्रः श्रीचा शक्तिः श्रीमद् हनुमान कीलकं श्रीरामचन्द्र प्रीत्यर्थे जपे विनियोगः अथ ध्यानं ध्यायेत् राजानुबाहुं धृतशरधनुषं पद्मपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्गारूढसीतां मुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारयुक्तं जटमुर्जटां मण्डलं रामचन्द्रम् इति ध्यानं नादस्य शतकोटिप्रविस्तरम् एकैकमक्षरं भूषामहापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुखमण्डितं सासीतूर्णधनुर्बाणं पाणिन्नक्तं चरान्तकं स्वलीलया जगत्त्रातुं माविर्भूतमजं विपुं रामरक्षां पठे प्राज्ञा पापग्निः सर्वकामदां शिरो मे राघवः पातु कालं दशरथात्मजः कौसल्येयो दुषो पातु विश्वामित्रप्रियश्रुति गानं पातु मखत्राता मुखं सौमित्रिवत्सला जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्दौ दिव्यायुधः पातु भुजौ गगनेशकार्मुकः गरौ सीतापतिः पातु हृदयं जामदग्नजित् मध्यं पातु खरद्वंसी नाभिं जाम्बवदाशयः सुग्रीवे शकटनी पातु शक्तिनी हनुमत्प्रभुः ऊर्ध्वगौतमः पातु रक्षः कुलविनाशकृत् जामिनी श्वेतकृत् पातु जङ्गे दशमुखान्तकः पादौ विभीषणश्रीधः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाय सुकृती पठे सचिरायु सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमाचारिणश्चर्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामभद्रेति रामचन्द्रेति वास्मरन् नरो न लिप्यते पापे मुक्तिं च विन्दति जलचैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्तात् सर्वसिद्धयः वज्रमञ्जननामेदं यो रामकवचं स्मरेत् अव्याहतान्य सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मामरः तथा लिखितवान् प्रातः प्रबुद्धो उदकौशिकः आरामकल्पवृक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः करुणो रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलार्चिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्यतां रक्षः कुलनिहन्तारौ त्रायैतानरगुत्तमौ आदसज्जधनुषा विशस्पृशा वक्षया सुवर्षङ्गसंज्ञिनौ रक्षणाय मम रामलक्ष्मणा भद्रतः पति सदैव गच्छताम् सन्नद्धकवची खड्गी चापबाणोधरो युवा गच्छन्मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेदयज्ञेश पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमेयः पराक्रमः नित्येतानि जपेत् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादयश्यामं पद्माक्षं पीत
काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरतारज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालु ज्ञानं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो